एकमेव बन्धनम् मृत्योर्मुक्षीयमृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनम् मृत्योर्मुक्षीयमृतात् ॐ असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्यो मा अमृतङ्गमय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्ष मङ्गलायतनूहरि ॐ गणानां त्वा गणपतिगुं अवामहे कविं कवीना उपमस्रवस्रमं ज्येष्ठराजं ब्रह्मणा ब्रह्मणस्वत आनश्रृणवन्नूतिपिस्सीदसादनम् ॐ श्रीमहागणपतये नमः ॐ ऐं सरस्वत्यै नमः ॐ श्रीगुरुभ्यो